दशमस्कन्धः अथ पञ्चविंशोऽध्यायः 25th chapter. श्रीशुक उवाच इन्द्रस्तदात्मनः पूजा विहतां नृप गोपेभ्यः कृष्णनाथेभ्यः नन्दादिभ्यश्चुकोपसः श्रीशुक उवाच इन्द्रस्तदात्मनः पूजां विज्ञाय विहतां नृपा गोपेभ्यः कृष्णनाथेभ्यः नन्दादिभ्यश्चुकोपसः धनं सामर्थकं नाम मेधानां च अन्तकारिणाम् इन्द्रः प्राचोदयत्क्रुद्धः वाक्यं च आहेशमान्युत सामर्थकं नाम मेधानां च अन्तकारिणाम् इन्द्रः प्राचोदयत्क्रुद्धः वाक्यं च आहेशमान्युत अहो श्रीमदमाहात्म्यम् गोपानां काननौकसाम् मर्त्यम् उपाश्रित्य ये चक्रुः देवहेलनम् यथा दृढै कर्ममयैः नामनौ निभैः ज्ञाम् आन्वीक्षिकीं हित्वा विशन्ति भवार्णवम् वाचालं बालिशं स्तब्धम् अज्ञं पण्डितमानिनम् तं मर्त्यमुपाश्रित्य गोपामे चक्रुरः प्रियम् निशां श्रियावलिप्तानाम् तेन आध्वायितात्मना श्रीमदस्तम्भम्
अशोनयत संशयम् पशोन्नयत संशयम् येषां श्रियावलिप्तानां कृष्णेन आत्माहितात्मनां दुर्गश्रीमदस्तम्भम् पशोन्नयत संशयम् अहं च ऐरावतं नागम् ऐरावतं नागम् अहं च ऐरावतं नागम् आरुह्यानुव्रजे व्रजम् आरुह्यानुव्रजे व्रजम् आरुह्यानुव्रजे व्रजम् अनुद्गणैः महावीर्यैः गणैः महावीर्यैः मरुद्गणैः महावीर्यैः प्रगोष्ठजिघांसया प्रकोष्ठजिघांसया नन्दकोष्ठजिघांसया अहं च ऐरावतं नागम् आरुह्यानुव्रजे व्रजम् मरुद्गणैः महावीर्यैः नन्दकोष्ठजिघांसया उवाच श्रीशुक उवाच भगवता ज्ञप्ता ब्रह्मभवताज्ञप्ता ब्रह्मभवताज्ञप्ता निर्मुक्तबन्धनाः मेधानिर्मुक्तबन्धनाः गोकुलमासारैः नन्दगोकुलमासारैः दयामासु रोजसा पीडयामासु रोजसा श्रीशुक उवाच इत्थं भगवता ज्ञप्ता मेधानिर्मुक्तबन्धनाः नन्दगोकुलमासारैः पीडयामासु रोजसा नोतमाना विद्युद्भिः योतमाना विद्युद्भिः अनन्तस्तनयित्नुभिः तैः मरुद्गणैर्नुम्ना तीव्रैः मरुद्गणैर्नुम्ना वर्षुः जलशर्कराः जलशर्कराः विद्योतमाना विद्युद्भिः स्तनन्तस्तनयितुभिः तीव्रैः मरुद्गणैर्नुम्ना वर्षो जलशर्कराः पूर्णा स्थूला वर्षधारा स्थूला वर्षधारा तस्वभ्रेक्ष्वभीक्ष्णशः भ्रेष्ठभीक्ष्णशः औघैः प्लाव्यमाना भूः प्लाव्यमाना भूः नादृश्यतनतोन्नतम् नादृश्यतनतोन्नतम् स्थूला वर्षधारा कुञ्जस्वभ्रेष्ठभीष्णशः जलोभिः प्लाव्यमाना भूः नादृश्यतनतोन्नतम् हरये नमः हरे